पतिः पतिराजः वृंदापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चारुलोचनः रामायण शरीरोऽयं रामी रामश्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्त प्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्बुज षट्पदः राधा लिंगन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृंदापतिः कोशनिधिः शोक विनाशकः चंद्रापतिश्चंद्रपति दंडकोदंड भंजनः रामो दाशरथी रामो वंश समुद्भवः आत्मरामोजित क्रोधो मोहान्ध भंजनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली हलधर प्रियः राधा मुखाब्ज मार्तंडो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानंदी वसुदेवात्मजो बली नीलांबरो रोहिणीयो जरासंधवधो मलः नागो नवाम्भो विरुदो वीरहा वरदो बली गोपथो विजयी विद्वान् विष्टः सनातनः परशुराम वचोग्राही वरग्राही श्रीगालः नवघोषोपदेष्टा च ग्राही सुदर्शनः वीरपत्नी यशस्त्राता जरा व्याधि विघातकः द्वारकावास तत्त्वज्ञो शनवरप्रदः यमुना वेग संहारी नीलांबरधर प्रभु विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनी भूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुन मुक्तिदः उलूखली महामानी दामबद्धा वैषमी भक्तानुकारी भगवान् केशवो
जलधारकाः केशवो जलधारकाः केशिहा मधुहा मोही केशिहा मधुहा मोही वृषासुरविघातकः वृषासुरविघातकः अघासुरविनाशी च अघासुरविनाशी च पूतना मोक्षदायकः पूतना मोक्षदायकः उज्जा विनोदी भगवान् उज्जा विनोदी भगवान् कंस मृत्युर्महामखी कंस मृत्युर्महामखी अश्वमेधो वाजपेयो अश्वमेधो वाजपेयो गोमेधो नरमेधवान् गोमेधो नरमेधवान् सन्दर्पकोटिलावण्य सन्दर्पकोटिलावण्य चन्द्रकोटि सुशीतलः चन्द्रकोटि सुशीतलः रविकोटि प्रतीकाशो रविकोटि प्रतीकाशो वायुकोटि महाबलः वायुकोटि महाबलः ब्रह्मा ब्रह्माण्डकर्ता च ब्रह्मा ब्रह्माण्डकर्ता च कमला वाञ्छितप्रदः कमला वाञ्छितप्रदः कमला कमलाक्षश्च कमला कमलाक्षश्च कमलामुखलोलुपः कमलामुखलोलुपः कमलाव्रतधारी च कमलाव्रतधारी च कमलाभः पुरन्दरः कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः महामायी महोत्कटः तारकारिः सुरत्राता तारकारी सुरत्राता नारीचक्षुभकारकः नारीचक्षुभकारकः विश्वामित्रप्रियो दान्तो विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः रामो राजीवलोचनः लङ्काधीपकुलध्वंसी लङ्काधीपकुलध्वंसी भीषणवरप्रदः विभीषणवरप्रदः सीतानन्दकरो रामो सीतानन्दकरो रामो वीरो वारीधिबन्धनः वीरो वारीधिबन्धनः खरदूषणसंहारी खरदूषणसंहारी साकेतपुरवासनः साकेतपुरवासनः चन्द्रावलीपतिः कूलः चन्द्रावलीपतिकूलः केशी कंसवधूमरः केशी कंसवधूमरः माधवो मधुहा माध्वी माधवो मधुहा माध्वी माध्वी को माधवो मधुः माध्वी को माधवो मधुः मुञ्जाटविगाह मनो मुञ्जाटविगाह मनो धेनुकारीर्धर्मात्मजः धेनुकारीर्धर्मात्मजः वंशीवटविहारी च वंशीवटविहारी च गोवर्धनवनाश्रयः गोवर्धनवनाश्रयः तथा तालवनोद्देशी तथा तालवनोद्देशी भाण्डीरवनशङ्खः भाण्डीरवनशङ्खः तृणावर्तकथाकारी तृणावर्तकथाकारी वृषभानुसुतापतिः वृषभानुसुतापतिः राधा प्राणसमो राधा राधा प्राणसमो राधा वदनाब्जमधुव्रतः वदनाब्जमधुव्रतः गोपीरञ्जनदैवज्ञो गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः लीलाकमलपूजितः क्रीडाकमलसम्मोह क्रीडाकमलसन्दोः गोपीका प्रीतिरञ्जनः गोपीका प्रीतिरञ्जनः रञ्जको रङ्गो रञ्जको रञ्जको रङ्गीरङ्गमहीरुहः रङ्गीरङ्गमहीरुहः कामः कामारिभक्तोऽयं कामः कामारिभक्तोऽयं पुराणपुरुषकविः पुराणपुरुषकविः नारदो देवलो भीमो नारदो देवलो भीमो बालो बालमुखाम्बुजः बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो पद्मनाभसुरश्रेष्ठो ब्रह्मा रुद्रो हि भूषितः ब्रह्मा रुद्रो विभूषितः गणानां त्राणकर्ता च गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः गणाश्रयो गणाध्यक्षः क्रोडीकृतजगन्मोहनः
जगत्त्रयः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभोद्धुरी मथुरावल्लभोद्धुरी भ्रमरः कुन्तली कुन्ती भ्रमरकुन्तली कुन्ती सुतरक्षी महामखी सुतरक्षी महामखी यमुना वरदाता च यमुना वरदाता च काश्यपस्य वरप्रदः कश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो शङ्खचूडवधोदामो गोपी रक्षणतत्परः गोपीरक्षणतत्परः पञ्चजन्यकरो रामी पञ्चजन्यकरोरामि रामी वनजो जयः रामी वनजोजयः फाल्गुनसखो फाल्गुनसखो विराधवधकारकः विराधवधकारकः रुक्मिणी प्राणनाथश्च रुक्मिणीप्राणनाथश्च सत्यभामा प्रियङ्करः सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः दानवृक्षो महाफलः अंकुशो भूसुरो भामो अंकुशो भूसुरो भामो भ्रामको हरिः भामको भामको हरिः सरलः शाश्वतो वीरो सरलशास्त्रतो वीरो यदुवंशी शिवात्मकः यदुवंशी स्वात्मकः प्रद्युम्नो बलकर्ता च प्रद्युम्नो